श्रीभगवानुवाच भूय एव महाबाहो शृणु मे परमं वचः यत्तेऽहं प्रीयमाणाय वक्ष्यामि हितकाम्यय न मे विदुः सुरगणाः प्रभवं च महर्षयः अहमादिर्हि देवानां महर्षीणां च सर्वशः यो मामजमनादिं च वेत्ति लोकमहेश्वरम् असम्मूढः समर्थ्येषु सर्वपापैः प्रमुच्यते बुद्धिर्ज्ञानमसम्मोहः क्षमा सत्यं दमः शमः सुखं दुःखं भवो भयं चाभयमेव च अहिंसा समता शुद्धिः तुष्टिः तपोदानं यशो यशः भवन्ति भावा भूतानां मत्त एव पृथग्विधा महर्षयः सप्त पूर्वे चत्वारो मनवस्तथा मद्भावा मानसा जाता येषां लोक इमा प्रजाः एतां विभूतिं योगं च मम यो वेत्ति तत्त्वतः स्वविकम्पेन योगेन युज्यते नात्र संशयः अहं सर्वस्य प्रभवो मत्तः सर्वः प्रवर्तते इति मत्वा भजन्ते मां बुधा भावसमन्विताः मच्चित्ता मद्गतप्राणाः बोधयन्तः परस्परं कथयन्तश्च मां नित्यं तुष्यन्ति च रमन्ति च तेषां सततयुक्तानां भजतां प्रीतिपूर्वकं ददामि बुद्धियोगं तं रमेण मामुपयान्ति ते तेषामेवानुकम्पार्थम् अहमज्ञानजं तमः नाशयाम्यात्मभावस्थः ज्ञानदीपेन भास्वता अर्जुन उवाच परं ब्रह्म परं धाम पवित्रं परमं भवान् पुरुषं शाश्वतं दिव्यमादिदेवम् अजं विभुम् आहुस्त्वां ऋषयः सर्वे देवर्षिर्नारदस्तथा असितो देवलो व्यास स्वयं चैव ब्रवीषि मे सर्वमेतद्रुतं मन्ये यन्मां वदसि केशव न हि ते भगवन् व्यक्तिं विदुर्देवानदानवा त्वयमेवात्मनात्मानं वेत्थत्वं पुरुषोत्तम भूतभावन भूतेश देवदेव जगत्पते न शक्नुमर्हस्य शेषेण भव्यात्मविभूतयः तां हृदि श्लोकां स्वां व्याख्याम् कथं विद्यामहं योगिन् त्वां सदा परिचिन्तयन् केषु केषु च भावेषु चिन्त्योऽपि भगवन् मया विस्तरेणात्मनो योगं विभूतिं च जनार्दन भूयः कथय तृप्तिः विशृण्वतो नास्ति मे मृतम् श्रीभगवानुवाच अन्तते कथयिष्यामि दिव्या ह्यात्मविभूतयः प्राधान्यतः कुरु श्रेष्ठ नास्त्यन्तो विस्तरस्य मे अहमात्मा गुडाकेश सर्वभूताशयस्थितः अहमादिञ्च मध्यञ्च भूतानामन्त एव च I am the self of all. I am the beginning and the end. आदित्यानामहं विष्णुर्ज्योतिषां रविरंशुमान् मरीचिर्मरुतामस्मि नक्षत्राणामहं शशि वेदानां सामवेदोऽस्मि देवानामस्मि वासवः इन्द्रियाणां मनश्चास्मि भूतानामस्मि चेतना रुद्राणां शङ्करश्चास्मि वित्तेशो यक्षरक्षसां वसूनां पावकश्चास्मि मेरुः शिखिरिणामहं पुरोधसां च मुख्यं मां विद्धि पार्थ बृहस्पतिम् सेनानीनामहं स्कन्धः सरसामस्मि सागरः महर्षीणां भृगुरहं गिरामस्मि एकमक्षरम् यज्ञानां जपयज्ञोऽस्मि स्थावराणां धनञ्जयः गिरामस्म्येकमक्षरम् I am Om. अश्वत्थः सर्ववृक्षाणां देवर्षीणां च नारदः गन्धर्वाणां चित्ररथः सिद्धानां कपिलो मुनिः उच्चैस्रवमश्वानां विद्धि माममृतोद्भवम् ऐरावतं गजेन्द्राणां नराणां च नराधिपम् आयुधानामहं वज्रं धेनूनामस्मि कामधुक् प्रजनश्चास्मि कन्दर्पः सर्पाणामस्मि वासुकी अनन्तश्चास्मि नागानां वरुणो यादसामहं पितॄणामर्यमा चास्मि
यमः संयमतामहम् प्रह्लादश्चास्मि दैत्यानां कालः कलयतामहं मृगाणां च मृगेन्द्रोऽहं वैनतेयश्च पक्षिणां पवनः पवतामस्मि रामः शस्त्रभृतामहं जषाणां मकरश्चास्मि स्रोतसामस्मि जाह्नवी सर्गाणामादिरन्तश्च मध्यं चैवाहमर्जुन अध्यात्मविद्या विद्यानां वादः प्रवदतामहम् अक्षराणामकारोऽस्मि द्वन्द्वः सामासिकस्य च अहमेवाक्षयः कालो धाताहं विश्वतो मुख मृत्युः सर्वगतश्चाहम् I am the death उद्भवश्च भविष्यताम् कीर्तिश्रीवाक्च नारीणां स्मृतिर्मेधा धृतिक्षमा बृहत्साम तथा साम्नां गायत्री छन्दसामहम् among all Veda mantras I am the Gayatri mantra मासानां मार्गशीर्षोऽस्मि the Margasirsha masa which is now I am that ऋतूनां कुसुमाकरः द्यूतं चलयतामस्मि तेजस्तेजस्विनामहं जयोऽस्मि व्यवसायोऽस्मि सत्त्वं सत्तवसामहं वृष्णीनां वासुदेवोऽस्मि among Vrishnis I am Vasudeva पाण्डवानां धनञ्जयः I am Arjuna among Pandavas मुनीनामप्यहं व्यासः among Munis I am Vyasa कवीनामुशना कविः दण्डो दमयतामस्मि नीतिरस्मि जिगीषतां मौनं चैवास्मि गुह्यानां ज्ञानं ज्ञानवतामहं यच्चापि सर्वभूतानां बीजं तदहमर्जुना I am the seed of all beings न तदस्ति विना यत्स्यान्मया भूतं चराचरं there is nothing other than me नान्तोऽस्ति मम दिव्यानां विभूतीनां परन्तप एष तु देशतः प्रोक्तो विभूते तद्विस्तरो मया यज्जद्विभूतिमुत्सत्यं श्रीमदूर्जितमेव वा तत्तदेवावगच्छत्वं मम तेजोंश सम्भवम् अथवा बहुनेतेन किञ्ज्ञातेनेव तवार्जुन विष्टभ्याहमिदं कृत्स्नमेकांशेन स्थितो जगत् Only in me, alone in me, the whole universe is established. It is Srimad Bhagavad Gita Upanishatsu Brahma Vidyayam Yoga Shastre Sri Krishna Arjuna Samvade Vibhuti Yogo Nama Dashamodhyayah Ekadashodhyayah Vishwarupa Sandarshanah Arjuna Uvacha Madanugrahaya Paramam Guhyamadhyatma Sanyitam Yatvayoktam Vachastena Mohoyam Vigato Mama भवाप्ययो हि भूतानां श्रुतौ विस्तरशो मया त्वत्तः कमलपत्राक्ष महात्म्यमपि चाव्ययम् एवमेतद्यथात्थत्वम् आत्मानं परमेश्वर द्रष्टुमिच्छामि ते रूपम् ऐश्वरं पुरुषोत्तमा. You have explained me your nature, but I want to see. मन्यसे तच्छक्यं मया द्रष्टुमिति प्रभो योगेश्वर ततो मे दर्शयात्मानमि अव्ययम्. You show me yourself. भगवानुवाच पश्य मे पार्थरूपाणि शतशोधसहस्रशः. O Arjuna, see thousands and thousands of my forms. नानाविधानि दिव्यानि नानावर्णाकृतीनि च पश्यादित्यान् वसून् रुद्रान् अश्विनौ मरुतस्तदा बहून्यदृष्टपूर्वाणि पश्याश्चर्याणि भारत इहैकस्थं जगत्कृत्स्नं पश्याद्य सचराचरं मम देहे गुणाकेश यच्छान्यद्द्रष्टुमिच्छसि न तु मां शक्यसे द्रष्टुम् अनेनैव स्वचक्षुषा दिव्यं ददामि ते चक्षुः पश्य मे योगमैश्वरम्. See my form with a divine eye. संजय उवाच एवमुक्त्वा ततो राजन् महायोगेश्वरो हरिः दर्शयामास पार्थाय परमं रूपमैश्वरम्. He showed his universal form. Aneka vaktranayana maneka adbhuta darshanam aneka divyabharanam devam divyanekojjadayudham. Multiple heads, multiple eyes, multiple hands, multiple weapons. Divyamalyambaradharam divyagandhanulepanam sarvascharyamayam devam anantam vishvatomukham divi surya sahasrasya bhavet yugapaduddhita यदि भासा दृशीश्चैव स्यात् भासस्त्वस्य महात्मनमा.
as if 1,000 suns have bursted. That light was there in him. Tatraikastham jagat kritsnam प्रविभक्तमनेकधा पश्यद्देवदेवस्य शरीरे पाण्डवस्तदा ततः स विस्मयाविष्टो हृष्टरोमा धनञ्जयः प्रणम्य शिरसा देवं कृताञ्जलिरभाषत. Arjuna got mesmerized, shocked by looking at the tremendous universal form. Then he said, Pashyami devans tava deva dehe sarvans tadha bhuta vishesha sanghan. I am seeing all beings. I am seeing all natural forces, devdas. Aneka bahudara vaktranetram aneka brahmanamisham kamalasanastham. I am seeing Brahma, Ishvara, everyone in you. Aneka bahudara vaktranetram pasyan tvam sarvato anantarupam. नान्तं न मध्यं न पुनस्तात् पश्यामि विश्वेश्वर विश्वरूपा. Infinite form spread in infinity I am seeing. Kiritinam gadinam chakrinam tejo rashim sarvato deeptamantam pashyami tvam durnireksham samantat deeptanalarkadjutim aprameyam tvam aksharam paramam veditavyam tvamasya vishwasya param nidharam tvam avyaya shashvata dharma gopta sanatanastvam purusho mato me anadi madhyantam ananta viryam अनन्तबाहुं शशिसूर्यनेत्रं पश्यामि त्वां दीप्तहुताशवक्त्रं स्वतेजसा विश्वमिदं तपन्तम् द्यावा पृथिव्योरिदरन्तरं हि व्याप्तत्वयैकेन दिशाश्च सर्वा. In all directions, the space and atmosphere and earth, everything is spread by you. अमीहि त्वां सुरसङ्घां विशन्ति केचित् गीताः प्राञ्जलयो गृह्णन्ति स्वस्तीत्युक्त्वा महर्षिसिद्धसङ्घाः स्तुवन्ति त्वां स्तुतिभिः पुष्कलाभिः रुद्रादित्या वसवो ये च विश्वेश्विनौ मरुतश्चोष्मपाश्च गन्धर्वयक्षासुरसिद्धसङ्घा वीक्ष्यन्ते त्वां विस्मिताश्चैव सर्वे. रूपं महत्ते बहुवक्त्रनेत्रं महाबाहु बहुबाहुरुपादं बहूदरं बहुदंष्ट्राकराळं दृष्ट्वा लोकाः प्रव्यथितास्तथाहं नभस्पृशं त्वं दीप्तमनेकवर्णं व्यात्ताननं दीप्तविशालनेत्रम् दृष्ट्वा हि त्वां प्रव्यथितान्तरात्मा धृतिं न विन्दामि शमं च विष्णो. दंष्ट्राकराळानि च ते मुखानि दृष्ट्वैव कालानलसन्निभानि दिशो न जाने च लभे च शर्म देव प्रसीद देवेश जगन्निवास. अमी च त्वां धृतराष्ट्रस्य पुत्राः सर्वैः सहैवावनिपालसङ्घैः भीष्मो द्रोणः सूतपुत्रस्तथासौ सहास्मदीयैरपि योधमुख्यैः वक्त्राणि ते त्वरमाणा ज्वलन्ति दंष्ट्राकराळानि भयानकानि केचिद्विलग्नादशनान्तरेषु सन्दृश्यन्ते चूर्णितैरुत्तमाङ्गैः. लेलिह्यसे ग्रसमानः समन्ताल्लोकान् समग्रान् वदनैर्ज्वलद्भिः तेजोभिरापूर्य जगत्समग्रं भासस्तवोग्राः प्रतिपन्ति विष्णो. You are licking away and consuming all beings. Everybody is going into you into flames and dying. Akhyahi me ko bhavanugraha रूपो नमोस्तु ते देववर प्रसीद विज्ञातुमिच्छामि भवान्तमाद्यम् Nahi prajanami cha tava pravrittim. Who are you? He asked. So the Lord replied, Kalosmi, I am time. I devour, I lick, I consume everything. I am time. Loka kshayakrit pravruddho lokan samahartumiha pravruttah hrudepi tvam na bhavishyanti sarve yeva sthita prachanikeshu yodha. Tasma, all these warriors in front of you are also getting absorbed into me in time. They are getting destroyed, absorbed. Tasmat tvamuttishta yasho labhasya. Therefore, you get up and fight war and get name for yourself. Even though maya evete nihata purvameva, they are already destroyed by me. Nihata purvameva nimitta matram bhava savyasa. You be just a namesake
killer of all these people. They are already killed by me. Dronancha Bhishmancha Jayadrathancha Karnancha Tathanyanapi Yodha Viran Maya Hatanstam Jahima Vyadhishtva Yudhyasva Jeta Sirane Sapatnan. You will be the victor. Come on, fight. Arjuna Uvacha एतत् श्रुत्वा वचनं केशवस्य कृताञ्जलिर्वेपमानः किरीटी नमस्कृत्वा भूय एवाह कृष्णं सगद्गदं भीतभीतः प्रणम्य स्थाने हृषिकेश तव प्रकीर्त्या जगत्प्रहर्षत्यनुरज्यते च रक्षांसि भीतानि दिशो द्रवन्ति सर्वे नमस्यन्ति च सिद्धसङ्घाः तस्माच्च तेन मेरन्महात्मन् गरीयसे ब्रह्मणोऽप्यादिकर्त्रे अनन्तदेवेश जगन्निवास त्वमक्षरं सरसत्तत्परं यत् त्वमादिदेवः पुरुषः पुराणः त्वमस्य विश्वस्य परं निधानं वेद्यं च वेत्तासि वेद्यं च परं च धाम त्वया ततं विश्वमनन्तरूप वायुर्यमोऽग्निर्वरुणस्य शाङ्कः प्रजापतिस्त्वं प्रपितामहश्च नमो नमस्तेऽस्तु सहस्रकृत्व पुनश्च भूयोऽपि नमो नमस्ते नमः पुरस्तादथ पृष्ठतस्ते नमोऽस्तु ते सर्वत एव सर्व अनन्तवीर्यामितविक्रमस्त्वं सर्वं समाप्नोति ततोऽसि सर्व सखेति मत्वा यत्प्रसभं यदुक्तं हे कृष्ण हे यादव हे सखेति अजानता महिमानं तमेदं मया प्रमादात् प्रणयेन वापि यच्चावः सार्धमसत्कृतोऽसि विहारशय्यासनभोजनेषु एकोऽथवाप्यच्युत तत्समं तत्क्षामये त्वामप्रम अहमप्रमेयं पितासि लोकस्य चराचरस्य त्वमस्य विश्वस्य परं गुरुर्गरीयान् न त्वत्समोऽस्त्यभ्यधिकः कोऽन्यो लोकत्रयेऽप्यप्रतिमप्रभाव तस्मात् प्रणम्य प्रणिधाय कायं प्रसादये त्वामहमीशमीड्यं पितेव पुत्रस्य सुखेव सख्युप्रियप्रियायार्हसि देव सोढुम् अदृष्टपूर्वं हृषितोऽस्मि दृष्ट्वा भयेन च प्रव्यथितं मनो मे तदेव मे दर्शयते रूपं प्रसीद देवदेश जगन्निवास किरीटिनं गदिनं चक्रहस्तम् इच्छामि त्वां द्रष्टुमहं तदैव तेनैव रूपेण चतुर्भुजे भुजेन सहस्रबाहु भव विश्वमूर्ते O Vishwarupa with 1,000 hands, 1,000 heads, and infinite form, I am not able to withstand this. I want to see a peaceful humanoid form with 4 hands, Chaturbhujena, Kirita and Gada, so that Vishnu Rupam which we see is what is requested by Arjuna to be shown to him rather than the terrifying universal form. Sri Bhagavan Vacha Maya Prasannena Tavarjunesam Rupam Param Darshitam Atma Yogat Tejomayam Vishwam Anantamadyam Yanme Tvadanyen Chadrishta Purvam Naveda Yajnadhyayane Nadanai Natapryabhidnatapobhirugraihi Evam Rupam Darshan Drishyamaham Loke Drashtum Tadanyeva Mate Vyadhamaj Vimudabhavo Drishyam Rupam Ityarjunam Vasudevas Tadhoktva Swakam Rupam Darshayamasa Bhuya Ashvasayamasa Eko Bhutva Punah Saumya Vapur Mahatma. He became peaceful form. Arjuna Vacha Drishtvedam Manusham Rupam Tava Saumyam Janardana Idanimasmi Samvratta Cheta Pragatingataha. This humanoid form, after seeing it, I am finding it very peaceful. Sudurdarshamidam Rupam Drushtavanasi Mama Devapyasya Rupasya Nityam Darshana Kankshana Naham Vedairna Tapasana Danena Chejya Shakya Evam Vidho Drashtum Drashtuvanasi Mam Yadha Bhaktya Tvananyaya Shakyam Aham Evam Vidho Arjuna. Only through bhakti you can reach me. Jnatum drashtum chatatvena praveshtum chavarantava. Mat karma krit mat paramo. Do everything for me. Mat bhakta sangavarjitaha. Nirvaira sarva bhuteshu. Yasamameti pandava. Om tatsaditi Srimad Bhagavad Gita Upanishats. Brahma Vidyayam Yoga Shastre Sri Krishna Arjuna Samvati. Vishwarupa Sandarshanamana Yoga. Ekadashodhyaya.
So having seen the Vishwarupa and the humanoid form, then Arjuna is asking in the Bhakti Yoga, Evam Satata Yuktaye Bhaktastvam Paryupasate Ye Chapyaksharam Vyaktam Teshanke Yoga Vittamaha Sri Bhagavan Vacha Mayavesya Mano Ye Mam Nitya Yukta Upasate Shraddhaya Parayopetaste Me Yukta Tamamata ये त्वक्षरमनिर्देश्यमव्यक्तं पर्युपासते सर्वत्र गमचिन्त्यं च कूटस्थमचलं ध्रुवं सन्नियम्येन्द्रियग्रामं सर्वं सन्नियम्येन्द्रियग्रामं सर्वत्र समबुद्धयः ते प्राप्नुवन्ति मामेव सर्वभूतहिते रता. Both who worship the formless Nirguna Brahman and those who worship me both reach the same destination. क्लेशो अधिकतरक्तेषाम् अव्यक्तासक्तचेतसाम् अव्यक्ता हि गतिर्दुःखम् देहवद्भिरवाप्यते. ये तु सर्वाणि कर्माणि मयि सन्न्यस्य मत्पराः योगेन मां ध्यायन्त उपासते तेषामहं समुद्धर्त मृत्युसंसारसागरात् भवामि न चिरात् पार्थ मय्यावेशितचेतसाम्. Those who are absorbed in me will be liberated from this samsara. तेषामहं समुद्धर्ता मृत्युसंसारसागरात् भवामि न चिरात् पार्थ मय्यावेशितचेतसां मय्येव मनाधत्स्व मयि बुद्धिं निवेशय निवसिष्यसि मय्येव अत ऊर्ध्वं न संशया अध चित्तं समाधातुं न शक्नोषि मयि स्थिरम् अभ्यासयोगेन ततो मामिच्छाप्तुं धनञ्जय अभ्यासेऽप्यसमर्थोऽसि मत्कर्म परमो भव मदर्थमपि कर्माणि कुर्वन् सिद्धिमवाप्स्यसि अधैसमप्यशक्तोऽसि कर्तुमद्योगमाश्रितः सर्वकर्मफलत्यागं ततः कुरु यथात्मवान् श्रेयो हि ज्ञानमभ्यासात् ज्ञानात् ध्यानं विशिष्यते ज्ञानात् कर्मफलत्याग त्यागात् शान्तिरनन्तरम् अद्वेष्टा सर्वभूतानां मैत्रः करुण एव च निर्ममो निरहङ्कारः समदुःखसुखक्षमी सन्तुष्टः सततं योगी यतात्मा दृढनिश्चयः मय्यर्पितमनो बुद्धिर्मामे वैश्यस्य संशयम् यस्मान्नो द्विजते लोको लोकान्नो द्विजते च यः हर्षामर्षभयोद्वेगैर्मुक्तो यः स च मे प्रियः यो न हृष्यति न द्वेष्टि न शोचति न काङ्क्षति शुभाशुभत्यागी यो मे भक्तः स मे प्रियः समशत्रौ च मुक्ते च तथा मानापमानयोः शीतोष्णसुखदुःखेषु समः सङ्गविवर्जितः तुल्यनिन्दास्तुतिर्मौनी सन्तुष्टो येन केनचित् अनिकेतस्थिरमतिर्भक्तिमान् मे प्रियो नरः ये तु धर्म्यामृतमिदं यथोक्तं पर्युपासते श्रद्धधाना मत्परमा भक्तास्ते अतीव मे प्रियाः इति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्म विद्यायां योगशास्त्रे श्रीकृष्णार्जुनसंवादे भक्ति योगो नाम द्वादशोऽध्यायः त्रयोदशोऽध्यायः क्षेत्र क्षेत्रज्ञ विभाग योगः अर्जुन उवाच प्रकृतिं पुरुषं चैव क्षेत्रं क्षेत्रज्ञमेव च एतद्वेदितुमिच्छामि ज्ञानं ज्ञेयं च केशव श्रीभगवानुवाच इदं शरीरं कौन्तेय क्षेत्रमित्यभिधीयते एतद्यो वेत्ति तं प्राहुः क्षेत्रज्ञ इति तद्विदः तत्क्षेत्रं यच्च यादृक् च यद्विकारि यतश्च यत् न च यो यत्प्रभावश्च तत्समासेन स शृणु ऋषिभिर्बहुधा गीतं छन्दोभिर्विविधैः पृथक् ब्रह्मसूत्रपदैश्चैव हेतुमद्भिर्विनिश्चितैः महाभूतान्यहङ्कारो बुद्धिरव्यक्तमेव च इन्द्रियाणि दशैकञ्च पञ्चचेन्द्रियगोचराः इच्छा द्वेषः सुखं दुःखं सङ्घातश्चेतना धृतिः एतत् क्षेत्रं समासेन सविकारमुदाहृतम् अमानित्वमदम्भित् अहिंसा क्षान्तिरार्जवम् आचार्योपासनं शौचं स्थैर्यमात्मविनिग्रह इन्द्रियार्थेषु वैराग्यम् अनहङ्कार एव च जन्ममृत्युजराव्याधि दुःखदोषानुदर्शनम् असक्तिरनभिष्वङ्गः
पुत्रदारगृहादिषु नित्यं समचित्तं च दृष्ट इष्टानिष्टोपपत्तिषु मयि चानन्ययोगेन भक्तिरव्यभिचारिणी विविक्तदेशसवित्तम् अरतिर्जनसंसदि अध्यात्मज्ञाननित्यत्वं सत्त्वज्ञानार्थदर्शनम् एतज्ज्ञानमिति प्रोक्तम् अज्ञानं यततोऽन्यथा ज्ञेयं यत्तत् प्रवक्ष्यामि यज्ञात्वा अमृतमश्नुते अनादिमत्परं ब्रह्म सत्तन्नासदुच्यते सर्वतः पाणिपादं तत्सर्वतोक्षिशिरोमुखम् सर्वतः श्रुतिमल्लोके सर्वमावृत्य तिष्ठति सर्वेन्द्रियगुणाभासं सर्वेन्द्रियविवर्जितम् असक्तं सर्वभृच्चैव निर्गुणं गुणभोक्तृ च बहिरन्तश्च भूतानामचरं चरमेव च भूतभर्तृ च तज्ञे सूक्ष्मत्वात् तदविज्ञेयं दूरस्थं चान्तिके च यत् अविभक्तं च भूतेषु विभक्तमेव च स्थितं भूतभर्तृ च तज्ज्ञेयं ग्रसिष्णुप्रभविष्णु च ज्योतिषामपि तज्ज्योति तमसः परमुच्यते ज्ञानं ज्ञेयं ज्ञानगम्यं हृदि सर्वस्य विष्ठितम् इति क्षेत्रं तथा ज्ञानं ज्ञेयं चोक्तं समास्तः मद्भक्तः एतद्विज्ञाय मद्भावायोपपद्यते प्रकृतिं पुरुषं चैव विद्यनादीवुभावपि विकारांश्च गुणांश्चैव विद्धि प्रकृतिसम्भवान् कार्यकारणकर्तृत्वे हेतुः प्रकृतिरुच्यते पुरुषः सुखदुःखानां भोक्तृत्वे हेतुरुच्यते पुरुषः प्रकृतिस्थो हि भुङ्क्ते प्रकृतिजान् गुणान् कारणं गुणसङ्गोऽस्य सदसद्यो निजन्मसु उपद्रष्टानुमन्ता च भर्ता भोक्ता महेश्वरः परमात्मेति चाप्युक्तो देहेऽस्मिन् पुरुषः परः एवं वेत्ति पुरुषं प्रकृतिं च गुणैः सह सर्वदा वर्तमानोऽपि स भूयोऽभिजायते ध्यानेनात्मनि पश्यन्ति केचिदात्मानमात्मना अन्ये साङ्ख्येन योगेन कर्मयोगेन चापरे अन्ये त्वेवमजानन्तः श्रुत्वान्येभ्य उपासते तेऽपि चातितरन्त्येव मृत्युं श्रुतिपरायणाः they see me in dhyana and they also learn from others यावत् सञ्जायते किञ्चित् सत्त्वं स्थावरजङ्गमं क्षेत्रक्षेत्रज्ञयोत् तद्विद्धि भरतर्षभ समं सर्वेषु भूतेषु तिष्ठन्तं समपरमेश्वरं विनश्यस्व विनश्यन्तं यः पश्यति स पश्यति समं पश्यन् हि सर्वत्र समवस्थितमीश्वरम् न हि नस्त्यात्मनात्मानं ततो याति परां गतिं प्रकृत्यैव च कर्माणि क्रियमाणानि सर्वशः यः पश्यति तदात्मानम् अकर्तारं न पश्यति स पश्यति यदा भूतपृथग्भावमेकत्वमनुपश्यति तत एव च विस्तारो ब्रह्म सम्पद्यते तदा अनादित्वात् निर्गुणत्वात् परमात्मायमव्ययः शरीरस्थोऽपि कौन्तेय न करोति न लिप्यते यथा सर्वगतं सौक्ष्म्यादाकाशं नोपलिप्यते सर्वत्रावस्थितो देहे तथात्मानोपलिप्यते यथा प्रकाशयत्येकः कृत्स्नं लोकमिमं रविः क्षेत्रं क्षेत्री तथा ज्ञानं कृत्स्नं प्रकाशयति भारत क्षेत्रक्षेत्रज्ञयोरेवमन्तरं ज्ञानचक्षुषा भूतप्रकृतिमोक्षं च ये विदुर्यान्ति ते पदम् इति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुनसंवादे क्षेत्रक्षेत्रज्ञयोगो नाम त्रयोदशोऽध्यायः चतुर्दशोऽध्यायः गुणत्रयविभागयोगः श्रीभगवानुवाच परं भूयः प्रवक्ष्यामि ज्ञानानां ज्ञानमुत्तमं यज्ञात्वा मुनयः सर्वे परां सिद्धिमतो गताः परम् इदं ज्ञानमुपाश्रित्य मम साधर्म्यमागताः सर्गेण चोपजायन्ते प्रलये च न वधन्ति च those who acquire this knowledge will get absorbed in me and they will not be born again. Mama yo nirmahat brahma tasmin garbham dadhamyaham sambhavas sarva bhutanam tato bhavati bharata
From me the Brahma comes and Brahma creates all universe. Sarvayonishu kaunteya murtaya sambhavanti ya tasam brahma mahadyonihi aham bija pradapita sattvam rajastamaiti guna prakriti sambhava nibadhnanti mahabaho loke dehe dehinam avyayam tatra sattvam nirmalatvat prakashakamanayam sukha sangena badhnati ज्ञान संगेन चानघ रजोरागात्मकं विद्धि तृष्णा संग समुद्भवम् तन्निबध्नाति कौन्तेय कर्म संगेन देहिनां तमस्त्वज्ञानजं विद्धि मोहनं सर्वदेहिनां प्रमादालस्य निद्राभिः तन्निबध्नाति भारत सत्त्वं सुखे संजयति रजः कर्मणि भारत ज्ञानमावृत्य ततः प्रमादे संजयत्युत रजस्तमश्चाभिभूय सत्त्वं भवति भारत रजसत्त्वं तमश्चैव तमः सत्त्वं रजस्तथा सर्वद्वारेषु देहेऽस्मिन् प्रकाश उपजायते ज्ञानं यदा तदा विद्याद् विवृद्धं तत्त्वमिच्छत लोभ प्रवृत्तिरारम्भः कर्मणामशमस्पृहा रजस्येतानि जायन्ते विवृद्धे भरतर्षभ अप्रकाशो अप्रवृत्तिश्च प्रमादो मोह एव च तमस्येतानि जायन्ते विवृद्धे कुरु नन्दन यदा सत्त्वे प्रवृद्धे तु प्रलयं याति देहभृत् तदोत्तमविदां लोकान् अमलान् प्रतिपद्यते he who dies in sattvic state will go to higher abodes, higher worlds. रजसि प्रलयं गत्वा कर्मसङ्गिषु जायते तथा प्रलीनस्तमसि मूढयोनिषु जायते कर्मणः सुकृतस्याहुः सात्विकं निर्मलं फलं रजसस्तु फलं दुःखम् अज्ञानं तमसः फलम् सत्त्वात् संजायते ज्ञानं रजसो लोभ एव च प्रमादमोहो तपसोद्भवतो अज्ञानमेव च ऊर्ध्वं गच्छन्ति सत्त्वस्था मध्ये तिष्ठन्ति राजसाः जघन्यगुणवृत्तिस्था अधो गच्छन्ति तामसाः नान्यं गुणेभ्यः कर्तारं यदा द्रष्टारमनुपश्यति गुणेभ्यश्च परं वेत्ति मद्भावं सोऽधिगच्छति गुणानेतानतीत्यत्रीन् देहि देहसमुद्भवान् जन्म मृत्यु जरा दुःखैः सर्वविमुक्तो अमृतमश्नुते अर्जुन उवाच कैर्लिङ्गैः स्त्रीन् गुणानेतानतीतो भवति प्रभो किमाचारः कथं चैतां त्रीन् गुणानतिवर्तते श्रीभगवानुवाच प्रकाशं च प्रवृत्तिं च मोहमेव च पाण्डव न द्वेष्टि सम्प्रवृत्तानि न निवृत्तानि काङ्क्षति उदासीनवदासीनो गुणैर्यो न विचाल्यते गुणा गुणेषु वर्तन्त इत्युक्तायोऽवतिष्ठति नेङ्गते समदुःखः सुखस्वस्थः समलोष्ठाश्मकाञ्चनः तुल्यप्रिया प्रियो धीरस्तुल्यनिन्दात्मसंस्तुतिः मानापमानयोस्तुल्यस्तुल्यो मित्रारिपक्षयो सर्वारम्भपरित्यागी गुणातीतः स उच्यते गुणातीता is like स्थित प्रज्ञा मांचयो अव्यभिचारेण same as the पराभक्ति भक्ति योगेन सेवते गुणानि समतीत्येतान् ब्रह्म भूयाय कल्पते ब्रह्मणो हि प्रतिष्ठाम् अमृतस्य च अव्ययस्य शाश्वतस्य च धर्मस्य सुखस्यैकान्तिकस्य च इति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुनसंवादे गुणत्रयविभागयोगो नाम चतुर्दशोऽध्यायः अथ पञ्चदशोऽध्यायः पुरुषोत्तमप्राप्तियोगः भगवानुवाच ऊर्ध्वमूलमधः शाखम् अश्वत्थं प्राहुरव्ययम् छन्दांसि यस्य पर्णानि यस्तं वेद स वेदवित् अधश्चोर्ध्वं च प्रसृतास्तस्य शाखा गुणप्रवृद्धा विषयप्रवाळाः अधश्च मूलान्यनुसन्ततीनि कर्मानुबन्धीनि मनुष्यलोके न रूपमस्येह तथोपलभ्यते नान्तो न चादिर्न च सम्प्रतिष्ठा
अश्वत्थमेनं सुविरूढमूलम् असङ्गशस्त्रेण दृढेन चित्वा ततः परं तत्परिमार्गितव्यम् यस्मिन् गता न निवर्तन्ति भूयः निर्मानमोहाजितसङ्गदोषाध्यात्मनित्या विमृश्य कामान् द्वन्द्वैर्विमुक्ता सुखदुःखसङ्गैः गच्छन्त्यमूढा पदमव्ययम् तत् न तद्भासयते सूर्यो न शशाङ्को न पावकः यद्गत्वा न निवर्तन्ते तद्धाम परमं मम ममैवांशो जीवलोके जीवभूतः सनातनः मनःषष्ठानीन्द्रियाणि प्रकृतिस्थानि कर्षति शरीरं यदावाप्नोति यच्चाप्युत्क्रामतीश्वरः गृहीत्वेतानि संयाति वायुर्गन्धानि वाशयात् श्रोत्रं चक्षुस्पर्शनं रसनं घ्राणमेव च अधिष्ठाय मनश्चायं विषयात् उपसेवते उत्क्रामन्तं स्थितं वापि भुञ्जानं वा गुणान्वितम् विमूढा नानुपश्यन्ति पश्यन्ति ज्ञानचक्षुषा यतन्तो योगिनश्चैनं पश्यन्त्यात्मन्यवस्थितम् यतन्तोऽप्यकृतात्मानो नैवां पश्यन्त्य चेतसा यदादित्यगतं तेजो जगद्भासयते अखिलम् यच्चन्द्रमसि यच्चाग्नौ तत्तेजो विद्धि मामगम् गामाविश्य च भूतानि धारयाम्यहमोजसा पुष्णामि चौषधीः सर्वाः सोमो भूत्वा रसात्मकः अहं वैश्वानरो भूत्वा प्राणिनां देहमाश्रितः प्राणापानसमायुक्तः पचाम्यन्नं चतुर्विधम् सर्वस्य चाहं हृदि सन्निविष्टो मत्तस्मृतिर्ज्ञानमपोहनं च वेदैश्च सर्वैरहमेव वेद्यो वेदान्त पुरुषो लोकेऽक्षरश्चाक्षर एव च क्षरः सर्वाणि भूतानि कूटस्थोऽक्षर उच्यते उत्तमः पुरुषस्त्वन्यः परमात्मेत्युदाहृतः यो लोकत्रयमाविश्य बिभर्त्रव्ययः ईश्वरः यस्मात्क्षरमतीतोऽहमक्षरादपि चोत्तमः अतोऽस्मि लोके वेदे च प्रथितः पुरुषोत्तमः यो मामेवमसम्मूढो जानाति पुरुषोत्तमं स सर्वविद् भजति मां सर्वभावेन भारत इति गुह्यतमं शास्त्रम् इदमुक्तं मया नघ एतद्बुद्ध्वा बुद्धिमान् स्यात् कृतकृत्यश्च भारत ॐ तत्सदिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुनसंवादे पुरुषोत्तमप्राप्तियोगो नाम पञ्चदशोऽध्यायः अथ षोडशोऽध्यायः दैवासुरसम्पद्विभागयोग श्रीभगवानुवाच अभयं सत्त्वसंशुद्धिर्ज्ञानयोगव्यवस्थितिः दानं दमश्च यज्ञश्च स्वाध्यायस्तप आर्जवम् अहिंसा सत्यमक्रोधत्यागक्षान्तिरपैशुनम् दया भूतेष्वलोलुप्त्वं मार्दवं ह्रीरचापलं तेज क्षमा धृतिः शौचमद्रोहो नाभिमानिता भवन्ति सम्पदां दैवीम् अभिजातस्य भारत दम्भो दर्पोऽभिमानश्च क्रोधो पौरुष्यमेव च अज्ञानं चाभिजातस्य पार्थ सम्पदमासुरीम् दैवी सम्पद्विमोक्षाय दैवी सम्पद्विमोक्षाय निबन्धायासुरीमता मासु च सम्पदं दैवीं मानसोऽपि पाण्डव द्वौ भूतसर्गौ लोकेऽस्मिन् दैवासुर एव च दैवो विस्तरश प्रोक्त आसुरीं पार्थ मे शृणु प्रवृत्तिं च निवृत्तिं च न जनारासुराः न शौचं चापि नाचारो सत्यं तेषु विद्यते
असत्यमप्रतिष्ठं ते जगदाहुरनीश्वरम् अपरस्परसम्भूतं किमन्यत् कामहेतुकम् एतां दृष्टिमवष्टभ्य नष्टात्मानो अल्पबुद्धयः प्रभवन्त्युग्रकर्माणः क्षयाय जगतो हिताः काममाश्रित्य दुष्पूरं दम्भमानसमन्विताः मोहात् गृहीत्वा सद्ग्रहान् प्रवर्तन्ते यसूयकाः चिन्तामपरिमेयाञ्च प्रलयान्तामुपास्थिताः कामोपभोगपरमा एतावदिति निश्चिताः आशापाशशतैर्बद्धा कामक्रोधपरायणाः ईहन्ते कामभोगार्थम् अन्यायेनार्धसञ्चयान् इदमद्य मया लब्धमिमं प्राप्स्ये मनोरथम् इदमस्तीदमपि भविष्यति पुनर्धनम् हसौ मया हतः शत्रु निश्चया ईश्वरोऽहमहं भोगी सिद्धोऽहं बलवान् सुखी आढ्यो अभिजनवानस्मि कोऽन्योऽस्ति सदृशो मया यक्ष्ये दास्यामि मोदिष्य इत्यज्ञानविमोहिताः अनेकचित्तविभ्रान्ता मोहजालसमाश्रिताः प्रसक्ता कामभोगेषु पतन्ति नरकेषु च आत्मसम्भाविता स्तब्धा धनमानमदान्विताः यजन्ते नाम यज्ञैस्ते दम्भेनाविधिपूर्वकम् अहङ्कारं बलं दर्पं कामं क्रोधं च संश्रिताः ममात्मा परदेहेषु प्रविस्मन्तोऽभ्यसूयकाः तानहं द्विषतः क्रूरान् संसारेषु नरात्मान् क्षिपामजस्रमशुभान् आसुरीष्वेव योनिषु आसुरीं योनिमापन्ना मूढा जन्मनि जन्मनि मामप्राप्यैव कौन्तेय ततो यान्त्यधमां गतिम् त्रिविधं नरकस्येदं द्वारं नाशनमात्मनः कामक्रोधस्तथा लोभः तस्मादेतत्त्रयं त्यजेत् एतैर्विमुक्तः कौन्तेय तमोद्वारैस्त्रिभिर्नरः आचरत्यात्मनः श्रेयः ततो याति परां गतिम् यः शास्त्रविधिमुत्सृज्य वर्तते कामकारतः न स सिद्धिमवाप्नोति न सुखं न परां गतिम् तस्मात् शास्त्रं प्रमाणन्ते कार्याकार्यौ व्यवस्थितौ ज्ञात्वा शास्त्रविधानोक्तुं कर्म कर्तुमिहार्हसि ओं तत्सदिति श्रीमद् भगवद्गीतासूपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुनसंवादे दैवासुरसम्पद्विभागयोगो नाम षोडशोऽध्यायः श्रीभगवद्गीता सप्तदशोऽध्यायः श्रद्धात्रयविभागयोगः अर्जुन उवाच ये शास्त्रविधिमुत्सृज्य यजन्ते श्रद्धयान्विताः तेषां निष्ठां तु का कृष्ण सत्त्वमाहो रजस्तमा त्रिविधा भवति श्रद्धा देहिनां सर्व स्वभावज सात्विकी राजसी चैव तामसी चेति तां शृणु सत्त्वानुरूपा सर्वस्य श्रद्धा भवति भारत श्रद्धामयोऽयं पुरुषो यः श्रद्धस एव च यजन्ते सात्विका देवान् यक्षरक्षांसि राजसाः प्रेतान् भूतगणांश्चैव यजन्ते तामसा जनाः यशा अशास्त्रविहितं घोरं तप्यन्ते ये तपो जनाः दम्भाहङ्कारसंयुक्ताः कामरागबलान्विताः कर्षयन्तः शरीरस्थं भूतग्राममचेतसा मां चैवान्तः शरीरस्थं तान् विद्यासुरनिश्चयान् आहारस्त्वपि सर्वस्य त्रिविधो भवति भया यज्ञस्तथा तथा दानं तेषां भेदमिमं शृणु आयुस्सत्त्वबलारोग्य सुखप्रीतिविवर्धनाः रस्या स्निग्धा हृद्या आहाराः सात्विकप्रियाः खट्वाम्लत्युष्णतीक्ष्णरोक्षविदायिनः आहारा राजसस्येष्टाः दुःखशोकामयप्रदाः
यातयामं गतरसम्पूति परिषितयं चेत् उच्छिष्टमपि चामेध्यं भोजनं तामसप्रियम् अफलाकाङ्क्षिभिर्यज्ञो विधिदृष्टो य युज्यते यद्द्रष्टव्यमेति तत्समाधाय स सात्विकः अभिनन्दाय च तु फलं दम्भार्थमपि चैव यत् युज्यते भरतश्रेष्ठ तं यज्ञं विद्धि राजसं विधिहीनमसृष्टान्नं मन्त्रहीनमदक्षिणं श्रद्धारहितं यज्ञं तामसं परिचक्षते देवद्विजगुरुप्राज्ञपूजनं शौचमार्जवं ब्रह्मचर्यमहिंसा च शारीरं तपोच्यते अनुद्वेगकरं वाक्यं सत्यं प्रयहितं च यत् स्वाध्यायासनं चैव वाङ्मयं तपोच्यते मनःप्रसादः सौम्यत्वं मौनमात्मविनिग्रहः भावसंशुद्धिरित्येतद्मानसं तपोच्यते श्रद्धया परया तप्तं तपस्तत्त्रिविधं नरैः अफलाकाङ्क्षिभिः युक्तैः सात्विकं परिचक्षते सत्कारमानपूजार्थं दम्भो तपो दम्भेनैव च यत् क्रियते तदिह प्रोक्तं राजसं चलमध्रुवम् मूढग्राहेणात्मनो यः पीडया क्रियते तपः परस्योत्सादनार्थं वा तत्तामसमुदाहृतम् दातव्यमिति यद्दानं दीयते अनुपकारिणे देशे काले च पात्रे च तद्दानं सात्विकं स्मृतम् यत्तु प्रत्युपकारार्थं तमुद्दिश्य वा पुनः दीयते परिक्लिष्टं तद् राजसमुदाहृतम् अदेशकाले यद्दानमपात्रेभ्यश्च दीयते असत्कृतमवज्ञातं तत्तामसमुदाहृतम् ॐ तत्सदिति निर्देशो ब्रह्मणस्त्रिविधः स्मृतः ॐ तत्सत् is three sounds for Brahman. ब्राह्मणास्तेन वेदांश्च यज्ञाश्च विहिता पुराः तस्माद् ओमित्युदाहृत्य यज्ञदानतपक्रियाः प्रवर्तन्ते विधानोक्ता सततं ब्रह्मवादिनां तदित्यनभिसन्धाय फलं यज्ञतपक्रिया दानक्रियाश्च विविधा क्रियन्ते मोक्षकाङ्क्षिभिः सद्भावे साधुभावे च सदित्येतत् प्रयुज्यते प्रशस्ते कर्मणि तथा सच्छब्दः प्रार्थयुच्यते यज्ञे तपसि दाने च स्थितिः सदितोच्यते कर्म चैव तदर्थीयं सदित्येवाभिधीयते अश्रद्धया हुतं दत्तं तपस्तप्तं कृतं च यत् असदित्युच्यते पार्थ स च तत्प्रेत्यनो यः इति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रद्धात्रय विभागयोगो नाम सप्तदशोऽध्यायः नौ अष्टादशोऽध्याय लास्ट चैप्टर श्री भगवद्गीता अष्टादशोऽध्यायः मोक्षसन्न्यासयोगः अर्जुन उवाच सन्न्यासस्य महाबाहो तत्त्वमिच्छामि वेदितुं त्यागस्य च ऋषिकेश पृथक् केशिनिषूदन काम्यानां कर्मणां न्यासः सन्न्यास इत्युच्यते कवयो विदुः सर्वकर्मफलत्यागं प्राहुः त्यागं विचक्षणाः त्याज्यं दोषवित्येके कर्म प्राहुर्मनीषिणः यज्ञदानतपः कर्म न त्याज्यमिति चापरे निश्चयं शृणु मे तत्र त्यागे भरतसत्तम त्यागो हि पुरुषव्याघ्र त्रिविधः सम्प्रकीर्तितः यज्ञदानतपः त्याज्यम् न कार्यमेव तत् यज्ञो दानस्तपश्चैव पावनानि मनीषिणां यज्ञदान and tapas they purify the humans to superhumans एतान्यपि तु कर्माणि सङ्गं त्यक्त्वा फलानि च don't expect any result just do as a sacrifice to the Lord न मम कर्तव्यानि इति मे पार्थ निश्चितं उत्तमं नियतस्य तु सन्न्यासः कर्मणो नोपपद्यते मोहात् तस्य परित्यागतामसः परिकीर्तितः दुःखमित्येकत्कर्म कायक्लेशभयात् त्यजेत् प्रकृत्या राजसं त्यागं नैव त्यागफलं लभेत् if you give up something like chanting this Gita out of tiredness, exhaustion or boredom, then that is not called tyaga. That is escapism. कार्यमित्येव यत्कर्म नियतं क्रियते अर्जुन संगं त्यक्त्वा फलं चैव सत्यागः सात्विको मतः You perform all actions perfectly without any obsession or attachment to their results. That is sattvika tyaga.
न द्वेष्य कुशलं कर्म कुशलेनानुषज्यते त्यागी सत्त्वसमाविष्टो मेधावी छिन्न संशय न हि देहभृतांक शक्यं शक्युं कर्माण्यशेषतः. No person can give up all actions completely. Yes, to karma phalatyagi, but he can give up the results obsession. Satyagi ityabhe, such a person is called tyagi. Anishtham, ishtham, mishram cha trividham karmana phalam. For all our actions, we have three types of results: what we desire, what we don't desire, and mixture. Both. भवत्यत्यागिनां प्रेत्य तु सन्यासिनां क्वचित् पञ्चैतानि महाभाहो कारणानि निबोध मे सांख्ये कृतान्ते प्रोक्तानि ते सर्वकर्मणाम्. All activities have five agents: or adhishtanam, supervisor; tadha karta, the actor; karanam, the instruments; the pruthak vidham, vividhascha, pruthak cheshta, various type of actions; and finally the fifth is daivam, the luck or God, will of God. Shariravaং manobhiryat karma prarabhate naraha nyayam va viparitam va panchete tasya hetava. All actions have these five principles behind them. Tatrevam sadikartaram atmanam kevalam tu yaha nasyat akruta buddhitva na pashyati durmatihi yasya nahankruto bhavo. He who performs all actions without ego. बुद्धिर्यस्य न लिप्यते हत्वा स इमान् लोकान् न हन्ति न निबध्यते ज्ञानं ज्ञेयं परिज्ञाता त्रिविधा कर्मचोदना कर्मणं कर्म चेत्ति त्रिविधः कर्म संग्रहः ज्ञानं कर्म च कर्ता च त्रिधैव गुणभेदः प्रोच्यन्ते गुणसङ्ख्यास्तदास्मिन् सर्वभूतेषु येनैकं भावम् अव्ययमीक्षते अविभक्तं विभक्तेषु तज्ज्ञानं विद्धि सात्विकम्. The knowledge of one being which is in all is sattvic knowledge. Pruthakwena tu yajnanam nana bhavan pruthakvidhan veti sarveshu bhuteshu tajnanam vidhi rajasa. Multiplicity, when you see, that is rajasic state of knowledge. Yattu krishnavadekasmin karyen vyaktam ahetukam atatvadhyavadalpancha tat tamasamudahrutam niyatam sangarahitam aragam adveshatakrutam abhala prepsuna karma yattat satvikam uchyate. Controlled without attachment to the result, without raga and dvesha, performed without obsession to the result, such a karma is called sattvika. Yattu kamepsuna karma sa ahankarena vapunaha. With ego, with obsession to the result, if it is performed, it is called rajasic karma. Anubandham kshayam himsa anapekshincha paurusham mohada arabhyate. All action performed due to delusion, with violence and all kinds of attachments, that is tamasic karma. Mukta sango anaham vadi dhrut yutsaha samanvitaha. Detached from the results obsession, but having lot of dhruti and utsaha, determination and enthusiasm. Siddha siddhyor nirvikaraha sat karta sattvika uchyate. Such a person is called sattvika karta. Ragi karma bhala prepsur lubdho himsatmako ashuchi हर्ष शोक करता राजस परिकीर्तित अयुक्त प्राकृत स्तब्ध शठो नैकृतिको अलसः विषादी दीर्घ सूत्री च कर्ता तामस उच्यते बुद्धेर्भेदं भृतेश्चैव गुणतस्त्रिविधं दृढो प्रोच्यमानमशेषेण पृथक् प्रवृत्तिं च निवृत्तिं च कार्यकार्यो भयाभये बन्धं मोक्षं च या वेत्ति बुद्धिः सा पार्थ सात्विकी. Satviki buddhi is able to discriminate good and bad, doable and non-doable, bonding and non-bonding. Yaya dharmam adharmam cha karyam cha akaryameva cha ayathavat prajanati buddhi sa partha rajasi. Rajasic buddhi will not be able to know clearly what is dharma and what is adharma, what is to be done and what is not to be done. And tamasi buddhi will think the opposite. Adharmam dharmam iti यामन्यते तमसावृता सर्वार्थान् विपरीतांश्च बुद्धिः सा पार्थतामसी धृत्वा यया धारयते मनः प्राणेन्द्रियक्रियाः योगेनाभिचारिण्या धृतिः सा पार्थ सात्विकी यया तु धर्मकामार्थान् धृत्वा धारयते अर्जुन प्रसंगेन फलाकांक्षी धृतिः सा पार्थ राजसी यया स्वप्नं भयं शोकं विषादं मदमेव च
सविमुञ्चति दुर्मेधान् धृतिः सा पार्थतामसी सुखं त्विदादीनं त्रिविधं शृणु मे भरतर्षभाभ्यासद्रमते यत्र दुःखान्तं च निगच्छति यत्तदग्रे विषमिव परिणामे अमृतोपमं यत् तत्सुखं सात्विकं प्रोक्तम् आत्मबुद्धिप्रसादजम् that which is painful in the beginning but will give immortal results is sattviki result. And Vishayendre Samyoga Agrataya Amrutopamam. Initially, it will be very tasty and very attractive, but finally, it will become poisonous. Pariname Vishamiva Tat Sukham. Such a Sukha is Rajasic Sukha. Yad Agre Chanubandhe Cha Sukham Mohanamatmanaha Tandralasya Pramadotham Tat Tamasamudahritam. न तदस्ति पृथिव्यां वा कविदीपिदेवेषु वा पुनः सत्त्वं प्रकृतिजैर्मुक्तं यदेभिः स्यात् त्रिगुणभिः. There is nothing in this universe without the three gunas. ब्राह्मण क्षत्रिय विशाम शूद्राणां च परं तप कर्माणि प्रविभक्तानि स्वभाव प्रभवैर्गुणैः. शमो दम. Brahmana karma is characterized by shama, dama, tapas, shaucham, kshanti, arjavamev च ज्ञानम विज्ञानम आस्तिक्यम ब्राह्मम कर्म स्वभावजम. क्षत्रिय कर्म शौर्यम तेजो धृतिर्दाक्ष्यम बुद्धे च युद्धे चाप्य अपलायनम दानम ईश्वर भावश्च क्षात्रम कर्म स्वभावजम. कृषि गौरक्षण वाणिज्यम वैश्य कर्म स्वभावजम. परिचर्यात्मकम कर्म शूद्रस्यापि स्वभावजम. स्वे स्वे कर्मणाभिरतः संसिद्धिं लभते नरः स्वकर्म निरतः सिद्धिं यदा विन्दति तत् शृणु. यतः प्रवृत्तिर्भूतानां येन सर्वमिदं ततं स्वकर्मणा तमभ्यर्च्य सिद्धिं विन्दति मानवः. श्रेयान् स्वधर्मो विगुणः परधर्मात् स्वनुष्ठितात् स्वभावनियतं कर्म कुर्वन्नाप्नोति किल्बिषम्. सहजं कर्म कौन्तेय सदोषमपि न त्यजेत् सर्वारंभा हि दोषेण धूमेनाग्निवावृताः. असक्तबुद्धिरसर्वत्र जितात्मा विगतस्पृतः नैष्कर्म्य सिद्धिं परमां संन्यासेनाधिगच्छति. So Naishkarmya Siddhi, not doing anything, will be achieved by a person who is detached, asakta buddhi sarvatra, jitatma, fully self-conquered, vigataspruha, naishkarmya siddhim paramam sannyasena. He will automatically achieve parama sannyasa. Siddhim prapto yadha brahma tadhapnoti nibodhame samasani cha kaunteya nishtha jnanasya yapara buddhya vishuddhaya yukto धृत्या आत्मानं नियम्य च शब्दादीन् विषयान् त्यक्त्वा व्यक्त्वा रागद्वेषौ पुनर्व्युदस्य च विविक्तसेवी लघ्वाशी यथवाक्कायमानसः ध्यानयोगपरो नित्यं वैराग्यं समुपाश्रितः. अहङ्कारं बलं दर्पं कामं क्रोधं परिग्रहं विमुच्य निर्ममः शान्तो ब्रह्मभूयाय कल्पते. ब्रह्मभूतप्रसन्नात्मा न शोचति न काङ्क्षति समः सर्वेषु भूतेषु मद्भक्तं लभते पराम्. भक्त्या मामभिजानाति यावानश्चास्मि तत्त्वतः ततो मां तत्त्वतो ज्ञात्वा विशते तदनन्तरम्. सर्वकर्माण्यपि सदा कुर्वाणो मद्व्यपाश्रयः. Performing all actions but depending on me and relying on me. मत्प्रसादाद् अवाप्नोति शाश्वतं padamavyayam. He will reach the highest abode through me. Chetasa sarvakarmani mai sanyastya. Renounce all your actions through your mind into me. Matparaha buddha yogamavasritya matchitta satatam bhava matchitta sarvadurgani matprasadat tarishyati. Absorbed in me, in your mind, you will conquer all your difficulties. Athachetam ahankarat nasrosis in vinasya. If you think that you can do against what I told, or due to your own ahankara, then you will be destroyed. Yad ahankara vasritya nayot seiti manyase mitheva vyasayante prakritistham niyokshati. If you think you can stop fighting war out of your ahankara, it is a myth. You will be forced to act. Swabhava jena kaunteya nibaddha svena karmana kartum nechasi and mohat tarishyati avashopiti. You will be forced to act in all the actions which you are being qualified. Ishvara sarvabhutanam hriddeshe pardhatisthati. Ishvara lives in the heart of all beings.
Brahmayan Sarvabhutani. He drives all beings. Yantra Rudhani Mayaya. Like a robot, you will be driven. Tameva Saranam Gacha. Therefore, surrender to him. Sarvabhavena Bharata. Tat Prasadat Param Shantim. If you surrender by the grace of, divine grace of the Lord, you will get peace. Param Shantim Sthanam Prapshasi Shashvatam. Itite Jnanamakyatam. This knowledge given to you, Guhyat Guhyataram, secret, more secret than all secrets. Vimrishyatada Aseshena Yadhechastada. You analyze yourself and do what you want to do. He gave that freedom to take the final decision on your own free will. सर्वगुह्यतमं भूय शृणु मे परं वचः इष्टोऽसि मे दृढमित्थतो वक्ष्यामि ते हितम् मन्मना भव मद्भक्तो मद्याजी मां नमस्कुरु मामे वैश्यसि सत्यं ते प्रतिजाने प्रियोऽसि मे सर्वधर्मान् परित्यज्य गिव अप ऑल धर्मास् मामेकं शरणं व्रज surrender to me aham tva sarva papebhyo mokshayishyami. I will redeem you from all your sins. Idam te na tapaskaya. This Gita delivery should not be given to a person who is not performing tapasya, na abhaktaya, who is not a bhakta, kadachana, never, na cha asrushase vacham, na jamam yobhya, not to a person who will oppose and attack and criticize me. Ya idam paramam guhyam, this top secret knowledge, yad bhakte shvabhidhyasyati, bhakti maisa param krutva mame vaishyat samshaya. रज तस्मान् मनुष्येषु कश्चिन् मे प्रकृतमः भविता च तस्माद् अन्यः प्रेतवो अध्येष्यते च यदेमं धर्म्यं संवादमावयो ज्ञानयज्ञेन तेनाहम् इष्टस्यामि इति मिति. This is ज्ञानयज्ञ, the conversation. श्रद्धावान् अनसूयश्च शृणुयादपि यो नरः. A person who listens to it also, so abhi muktah, he will be liberated. Subhan lokan prapniyat punyakarmanam. So today we have listened to it and we will definitely go to Punyalokas. Kachreta Sutam Partha, Ekagrena Chetasa, with concentrated mind. Kaschid Ajnana Sammoha, Pranashtante Dhananjaya. He who doesn't listen to it will be destroyed. He who listens to this with deep concentration will be elevated and liberated. Arjuna Vacha, Arjuna now finally declares, Nashto Mohaha, my moha, my delusion is destroyed. Smritir Labdhva, I am regained my old discriminatory power of memory. Tat Prasada, because of your grace, Maya Chuta, Sthitosmi Gata Sandheha, all my doubts are gone. Karishye Vachanam Tava, I shall do what you told me to do. Sanjayo Vacha, Ityaham Vasudevasya, Pardhasya Mahatmanaha. Samvadam, Himasrausham, Adbhutam, Romaharshanam. This dialogue between Krishna and Arjuna is fantastic, most wonderful, and romantic. Vyas Prasadat Sudwan, due to Vyasa's kindness, I am able to listen to it. Etat Guhyatamam Param Yogam, Yogeshwarat Krishnat Sakshat Kathayat Swayam. Rajan Samsmritya Samsmritya. O Raja, O Dhritarashtra, thinking again and again, remembering again and again. Samvadamidam Adbhutam. This Adbhuta Samvada. Keshavarjuna Yo Punyam. Rishyami cha muhurmuhu. I am so happy. I am becoming happier and happier. Tacha Samsmritya Samsmritya. Rupam Atyadbhutam. Remembering again and again Lord's appearance in delivering this Gita. Vismayo me Mahan Rajan. Rishyami cha punah punaha. Tacha Samsmritya Samsmritya. रूपमच्युतं हरे विस्मयो मे महान् राजन् हृष्यामि च पुनर्मुनः राजन् संस्मृत्य संस्मृत्य संवादमिदम् अद्भुतं केशवार्जुनयो पुण्यं हृष्यामि च मुहुर्मुहुः यत्र योगेश्वर कृष्णो यत्र पार्थो धनुर्धरः तत्र श्रीर्विजयोर्भूति ध्रुवानीतिर्मति. इति श्री महाभारते शतसहस्रिकायां संहितायां वैयासिकायां श्रीमद्भीष्म पर्वणि श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्म विद्यायां योगशास्त्रे श्री कृष्णार्जुन संवादे मोक्ष संन्यास योगो नाम अष्टादशोऽध्यायः. ओम तत्सत्. Dhanyawad, Prabhu Garu. Thank you very much. Today we celebrated really the Krishna Gita Jayanti. We didn't think of such a long session, but then it happened so.
Hope all of you have enjoyed the day and hope it will carry on forward. It will have fantastic impact on your life. Thank you very much, sir. I never heard, first of all, such a lengthy pravachanam on Bhagavad Gita. Never this is the first time I'm doing it. And I have my book, my father's book. Namaskar. Right. Okay, I think we can close, or if somebody has anything to say, or I think they are immersed. Yeah. Can we continue? Okay. Just a minute. There's something written. Nothing. They're thanking. Thank you very much, sir. And we close the day. Thank you very much.